श्रीसिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेव जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रीङ्कारे प्रतिपालिका क्लीङ्कारे कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वें वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हूं हूङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं सं वीं दूं ऐं वीं हं चं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। आं ह्रीं ऊं पार्वती पूर्णा खां ह्रीं हूं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्तिहेतवे अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्ये रोदनं यथा। श्रीजगदम्बार्पणमस्तु। श्रीसिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेव जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रीङ्कारे प्रतिपालिका क्लीङ्कारे कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वें वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हूं हूङ्काररूपिण्यै जं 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 घनादिनि। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं टं तं पं यं सं वीं दुं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। आं ह्रीं ऊं पार्वती पूर्णा खां ह्रीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्तिहेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु। श्री सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रीङ्कारे प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वें वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हूं हूङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं सं वीं दुं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। आं ह्रीं हूं पार्वती पूर्णा खां ह्रीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्तिहेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु। श्री सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रीङ्कारे प्रतिपालिका। क्लीं काली कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हूं हुं हुङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं सं वीं दूं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु। श्री सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमाम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमाम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रींकारे प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हूं हुं हुङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं सं वीं दूं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु। श्री सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमाम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमाम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रींकारे प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी शां सीं सूं मे शुभं कुरु। हूं हूङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं टं तं पं यं सं वीं दूं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। आं ह्रीं ऊं पार्वती पूर्णा खां ह्रीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु। श्री सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमाम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिर्पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमाम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दने नमः कैटवहारिण्यै नमस्ते महिषार्दिने। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। अयङ्कारे श्रेष्ठरूपायै ह्रींकारे प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी शां सीं सूं मे शुभं कुरु। हूं हूङ्काररूपिण्यै जं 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 घनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं टं तं पं यं सं वीं दूं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीतं कुरु कुरु स्वाहा। आं ह्रीं ऊं पार्वती पूर्णा खां ह्रीं हूं खेचरी तथा शां सीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्ये रोदनं यथा। श्री जगदम्बार्पणमस्तु।